हरे कृष्ण ओम नमः भगवते वासुदेवाय। श्रीमद् भगवद गीता त्रयोदश अध्याय प्रकृति पुरुष विवेकी अर्जुन उवाच प्रकृति पुरुषं चैव क्षेत्रं क्षेत्रमेव च एतत् वेदितुमिच्छामि यैनं ज्ञेयं च केशव श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्तभिधीयते यो वेति तं प्राहुः क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञं चापि मम विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्गानम् यत्तज्ज्ञानं मतो मम तत्क्षेत्रं यच्च यद्विच्च यद्विकारी यतोश्चो यत् सचो यत्र भावश्च तत्समासे कलेशो ऋषिभिर्बहुधागीतम् छन्दोभिर्विविधोऽपि पृथा ब्रह्मसूत्रापदश्चैव हेतो मद्विनिश्चितो महाभूता बुद्धिरो व्यक्तमेव च इन्द्रियाणि दशेन्द्रं च पञ्चचेन्द्रियगोचरः इच्छादेशसुखं दुःखं संघातश्चेतनाभिः एतत् क्षेत्रं समासेन सदीकारमुदारितम् अमानित्वम् अदुम्भित्वम् अहिंसं शान्तिराजवाम् आचार्योपासनं शौचम् स्थैर्य आत्मविनिग्रह इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्ममृत्युजराव्याधि दुःखदोषानुदर्शना आसक्तिरन विषङ्गः पुत्रदानादिहादिषु नित्यं च समचित्वक्तम् इष्ट अनिष्टोपपत्तिषु मोहिच्च अनन्ययोगेन भुक्तिरव्यभिचारिणी विविक्तो देशसेवित्तम् आरतिर्जनसंसदि अध्यात्मज्ञानचित्त्वं तत्त्वज्ञानार्थदर्शनम् एतद्ज्ञानमिति प्रोक्तं ज्ञानं यत् अत अन्यथा ज्ञेयं यत् तत्र वक्ष्यामि यत्तत्त अवृतम् अश्रुते अनादिमत् परं ब्रह्म न सत्तत् न असत् उच्यते सर्वतः प्राणिपादं तत् सर्वतः अशिशिरामुखात् सर्वतः श्रुतिमतोल्लोके सर्वमावृत तिष्ठति सर्वेन्द्रियगुणोऽवासम् सर्वेन्द्रियविवर्जितम् आसक्तं सर्ववृच्चैव निर्गुणं गुणभुक्ति च बहिरन्तश्च भूतानाम् आचारं चारमेव च सूक्ष्मतत्त्वम् अविज्ञेयम् दूरस्थं चान्तिक जातात् अविभक्तं च भूतेषु विभक्तमिव च स्थिता भूतभक्त्री च तद्ज्ञेयम्
ज्योति श्यामा पिता ज्योति समशः परमुच्यते ज्ञानं ज्ञेयं ज्ञानागमम् इति सर्वस्वभीष्टितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं च तं समासतः मद्भक्तो एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विधि अनादियुभावपि विकारांश्च गुणांश्चैव विधि प्रकृति सम्भवात् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजागरणात् कारणङ्गोलसंज्ञस्य सदसर्यनिजन्मसु उपदष्टारमन्ता च भक्ता भोक्ता महेश्वरः परमत्वेति चतुष्टयो देहे अस्मिन् पुरुषापणः यः एवं व्यक्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयाभिजायते ध्यानात्मानि पश्यन्ति केचिदात्मानमात्मना अन्ये सङ्ख्येन योगेन कर्मयोगेन चापाये अन्ये तु एवम् अजानन्तः शुक्वन्निर्भ उपासते ते अपि चादुकर्मेभ्यः मृत्युं श्रुति परायणः यावत् सञ्जायते किञ्चित् सत्तं स्थावर जङ्गमात् क्षेत्रक्षेत्रसंयोगात् तद्विद्धि भरतर्षभात् समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यति विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नास्ति आत्मनमात्मनः न याति परं गतिः प्रकृतद्वाच कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथा आत्मनम् अकर्तारं स पश्यति यदा भूतापि तद्भावम् एकस्थमनु पश्यति तत यावच्च विस्तारम् ब्रह्म सम्पद्यते तदा अनादित्वनिगुणत्वात् परमात्मायमभयः शरीरस्थापि गुण्येयः न करोति न लिप्यते यथा सर्वगतं सूक्ष्मात् आकाशं न लिप्यते सर्वत्रावस्थितो देहो तथा आत्मा न लिप्यते यथा प्रकाशयते कः कृष्णं लोका इमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रं द्वयो एवं अन्तरज्ञान चक्षुषा भूतप्रकृतिमोक्षं च ये विदुरन्ति ते हरे कृष्णा हरे कृष्णा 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 हरे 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 रामा हरे रामा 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 हरे हरे इति जड़ पाठ्यपुस्तक मुक्ति विषय मुक्ति पुरुष नामक
শ্রীমদ ভগবদ গীতার ত্রয়োদশ অধ্যায়ে সকল শ্লোক ভক্তি সমাপ্ত। হরে কৃষ্ণ। ধন্যবাদ মাধুর্য মন্ডলকে গীতা ত্রয়োদশ অধ্যায় পালন করার জন্য। আপনাদের শান্তিপূর্ণ